श्रीमद् वाल्मीकि रामायणं सुन्दरकाण्डं सर्गं 31 एकत्रिंशः सर्गः श्रीरामवृत्तान्तकथनम् एवं बहुविधां चिन्तां चिन्तयित्वा महाकपिः संश्रये मधुरं वाक्यं वैदेह्या व्याजहारः। राजा दशरथो नाम रथकुञ्जरवाजिमान् पुण्यशीलो महाकीर्तिः ऋजुरासीन्महायशाः। राजर्षीणां गुणश्रेष्ठस्तपसाचर्षिभिः समः चक्रवर्ती कुले जातः पुरन्दरसमो बले अहिंसारतिरक्षूद्रो कृणी सत्यपराक्रमः मुख्यश्चेष्वागुवंशस्य लक्ष्मीवान् लक्ष्मीवर्तनः पार्थिवव्यञ्जनैर्युक्तः भृतुश्रीः पार्थिवर्षभः। पृथिव्यां चतुरन्तायां विश्रुतः सुगतः सुखी तस्य पुत्रः प्रियो ज्येष्ठस्ताराधिपनिबाननः रामो नाम विशेषज्ञः श्रेष्ठः सर्वधनुष्मताम्। रक्षिता स्वस्य वृद्धस्य स्वजनस्य च रक्षिता रक्षिता जीवलोकस्य धर्मस्य च परन्तपः तस्य सत्याभिसन्तस्य वृद्धस्य वचनात् पितुः सभार्यः सह च भ्रात्रा वीरः प्रव्राजितो वनं तेन तत्र महारण्ये मृगयरं परिधावता राक्षसा निगताः शूरा बहवः कामरूपिणः जनस्थानवधं श्रुत्वा हतौ च करदूषणौ ततस्त्वमर्षाबहृता जानकी रावणेन तु वञ्चयित्वा वने रामं मृगरूपेण मायया समार्गमानस्तां देवीं रामः सीतामनिन्दिताम् आससादवने मित्रं सुग्रीवं नाम वानरं ततः स वालिनं हत्वा रामः परपुरञ्जयः प्रायच्छत् कपिराज्यं तत् सुग्रीवाय महाबलः सुग्रीवेनापि सन्तिष्टा हरयः कामरूपिणः दिक्षु सर्वासु तां देवीं विचिन्वन्ती सहस्रशः अहं सम्पाति वचनात् शतयोजनमायताम् अस्या देहोर्विशालाक्ष्याः सागरं वेगवान् प्लुतः यथा रूपां यथा वर्णां यथा लक्ष्मीं च निश्चिताम् अश्रौषं राघवस्याहं सेयमासादिता मया वीररामैव मुक्त्वासौ वाचं वानरपुङ्गवः जानकी चापि तच्छ्रुत्वा विस्मयं परमं गता ततः सा वक्त्रकेशान्ता सुकेशीकेशसंवृतम् उन्नम्य वदनं बीरुष् सिंशुभावृक्षमैक्षत। नेक्स्ट 2 श्लोकास् मोक्षाब्धिरागम्। निशम्य सीता वचनं कबेश्च दिशश्च सर्वाः प्रतिशश्च वीक्ष्य स्वयं प्रहर्षं परमं जगाम सर्वात्मना राममनुस्मरन्ती सातिर्यकूर्त्वं च तथाप्यदस्तान् निरीक्षमाना तमचिन्त्य बुद्धिं ददर्श पिङ्गाधिपतेरमात्यं
वादात्मजं सूर्यमिवोदयस्तम् इति श्रीमद् रामायणे सुन्दरकाण्डे 31 सर्गः। सर्गं 32। 32 सर्गः। सीता हनुमत्शरणम्। ततः शाकान्तरे लीनं दृष्ट्वा चलितमानसा वेष्टितार्जुनवस्त्रं तं विद्युत्सङ्गादपिङ्गलं साददर्श कपिं तत्र प्रश्रितं प्रियवादिनं फुल्लाशोकोत्कराभासं तप्तचामीकरेक्षणम् मैथिली चिन्तयामास विस्मयं परमं गता। अहो भीममिदं रूपं वानरस्य दुरासतं दुर्निरीक्ष्यमिति ज्ञात्वा पुनरेव मुमोहसा विललापवृषं सीता करुणं भयमोहिता। राम रामेति दुःखार्ता लक्ष्मणेति च भामिनी रुरोध बहुधा सीता मन्दं मन्तस्वरा सती। सा तं दृष्ट्वा हरिश्रेष्ठं विनीतवदुपस्थितं मैथिली चिन्तयामास स्वप्नोऽयमिति भामिनी। नेक्स्ट कमिंग श्लोकास मोक्षाब्धिरागम। सा वीक्षमाना मृदुभुक्नवक्त्रं शाकामृगेन्द्रस्य यथोक्तकारं ददर्श पिङ्गाधिपतेरमाद्यं वादात्मजं बुद्धिमदां वरिष्ठं। सा तं समीक्ष्यैव वृषं विसंज्ञा गदासु कल्पेव बभूव सीता। चिरेण संज्ञां प्रतिलभ्य भूयो विचिन्तयामास विशालनेत्रा। स्वप्ने मयायं विकृतोऽत्यदृष्टः शाकामृगः शास्त्रगणैर्निषिद्धः। स्वस्त्यस्तु रामाय स लक्ष्मणाय तथा पितुर्मे जनकस्य राज्ञः। स्वप्नेऽपि नायं न हि मेऽस्ति निद्रा शोकेन दुःखेन च पीडितायाः। सुखं हि मे नास्ति यतोऽस्मि हीना तेनेन्दुपूर्ण प्रतिमाननेन। रामेति रामेति सदैव बुद्ध्या विचिन्त्य वाचा ब्रुवती तमेव। तस्यानुरूपां च कथां तमर्थम् एवं प्रपश्यामि तथा शृणोमि। अहं हि तस्यात्य मनोपवेन सम्पीडिता तद्गतसर्वभावा विचिन्तयन्ती सततं तमेव तथैव पश्यामि तथा शृणोमि। मनोरथस्यास्तीति चिन्तयामि तथापि बुद्ध्या च वितर्कयामि। किं कारणं तस्य हि नास्ति रूपं सुव्यक्तरूपश्च वदत्ययं मां। नमोऽस्तु वाचस्पतये सवज्रिने स्वयंभुवे चैव हुताशनाय च। अनेन चोक्तं यदिदं ममाग्रतो वनौकसा तच्च तथास्तु नान्यथा इति श्रीमद् रामायणे सुन्दरकाण्डे 32 सर्गः।